वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अद्य ज्येष्ठमासस्य कृष्णपक्षस्य चतुर्दशी तिथि। तदनुसारम 21 मई 2020 सद्गुरुवासरः सर्वेषां कृते सद्गुरोः कृपा भवेत्। अस्मिन् समये वयं यस्य श्लोकस्य अध्ययनं करिष्यामः सः श्लोकः चतुर्थ अध्यायस्य 11 श्लोकः अस्ति। तस्य श्लोकस्य वयं सम्प्रति अध्ययनं करिष्यामः। अस्माकं महावीरी विद्यालयस्य भैया बहन पूर्वं वयम् अस्य श्लोकस्य सस्वरगायनं कुर्मः। आगच्छन्तु भवन्तः। इमं श्लोकं वयं गायामः। ये यथा मां प्रपद्यन्ते, सम्यक् रीत्या शृण्वन्तु सर्वे। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। वदन्तु, भवन्तः अपि गायन्तु मया सह। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये, यह यौ ये बहुवचनम। यह यौ ये, जो लोग, यथा जैसे, जिस प्रकार से, माम द्वितीया विभक्ते एक वचनम, मुझे, हमको, हमें, माम अहम आवाम वयम, माम द्वितीया विभक्ते एक वचनम रूपम। प्रपद्यन्ते स्मरन्ति, भजन्ति। तांस तथा एव, उनको वैसे ही। तांस तथैव, उनको वैसा ही या वैसे ही। भजामि अहम, अहम भजामि, मैं भजता हूँ, मैं याद करता हूँ। मम वर्त्म, मम षष्ठी विभक्ते एक वचन। मम मेरा, मेरे, मेरी। मम मेरा, मेरे, मेरी। वर्त्म मार्गम, वर्त्म मार्गम। अनुवर्तन्ते, अनुसरन्ति, अनुवर्तन्ते अनुसरन्ति, अनुसरणं कुर्वन्ति। मनुष्याः, जनाः। पार्थ, हे अर्जुन, सर्वशः, सर्वप्रकारेण। मनुष्याः, ये मनुष्याः माम यथा प्रपद्यन्ते अहमपि तांस्तथैव भजामि। पुनः शृण्वन्तु।
अहम सरलीकरणं करोमि, अन्वयं करोमि, श्लोकस्य अन्वयं। ये मनुष्याः यथा मां प्रपद्यन्ते अहम तांस्तथैव भजामि। मम वर्त्म सर्वशः अथवा सर्वशः मम वर्त्म अनुवर्तन्ते। पुनः शृण्वन्तु। पार्थ अर्जुन ये मनुष्याः मां यथा प्रपद्यन्ते तान् अहं तथैव भजामि। मम वर्त्म सर्वशः मम वर्त्म अनुवर्तन्ते। सम्प्रति पुनः गायनं कुर्मः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्म अनुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये मनुष्याः, पार्थ, हे अर्जुन, ये मनुष्याः अर्थात मम ये भक्ताः येन प्रकारेण मां भजन्ति, मां स्मरन्ति, अहमपि तान् भक्तान् तथैव तेनैव प्रकारेण भजामि, स्मरामि। अत्र पश्यन्तु भवन्तः, ये मम भक्ताः यम इच्छन्ति, यथा कोऽपि वित्तम् इच्छन्ति, कोऽपि वित्तम् इच्छति, धनम् इच्छति, अहं धन प्रदानेनैव तस्य इच्छां पूरयामि। यतोहि मम ते भक्ताः अनेकैः मार्गैः माम एव अनुसरन्ति। भगवान वदति श्रीमद्भगवद्गीतायां यत् मम ते भक्ताः अनेकैः मार्गैः माम एव अनुसरन्ति, माम एव स्मरणं कुर्वन्ति। अतः अहमपि तेनैव माध्यमेन, यथा यह भक्तः यम इच्छति, कोऽपि आरोग्यम इच्छति, तर्हि अहं तस्य स्वास्थ्यम् उत्तमं कर्तुं प्रयत्नं करोमि, सः स्वस्थः भवति। मम वर्त्मा मेरे ही मार्ग से अनुवर्तन्ते, वे सभी अनुसरण करते हैं, सर्वशः सर्व प्रकार से। मम भक्ताः अनेकैः मार्गैः माम एव स्मरन्ति। मार्गाः तु अनेकाः सन्ति भगवत् प्राप्त्यर्थं। तर्हि मम यः भक्तः यदिच्छति अहं तस्य मनोकामनां, तस्य इच्छां पूरयामि, यतोहि सः मम भक्तः अस्ति। पुनः मध्ये गायामः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। हे पार्थ, हे अर्जुन, जो भक्त मुझे जिस प्रकार से भजता है अर्थात याद करता है, जो भक्त जिस प्रकार से, जिस नियत से, जिस इच्छा से
जिस वस्तु पदार्थ के लिए मुझे भजता है अर्थात मुझे याद करता है, मैं भी उसकी इच्छा की पूर्ति करने के लिए उसको भजता हूँ, याद करता हूँ, अर्थात उसकी इच्छा, उसकी मनोकामना को पूर्ण कर देता हूँ। क्यों? यतो ही, क्योंकि वह सभी मेरे भक्त, वे सभी मेरे भक्त सब प्रकार से मेरे ही मार्ग का अनुसरण करते हैं, मेरे ही मार्ग का अनुसरण करते हैं, वे सब मेरे अनुयायी हैं, वे सब मेरे फॉलोअर हैं। भैया जी, दीदी जी, अस्य श्लोकस्य एकम दृष्टान्तम अहम स्मरामि। तम दृष्टान्तम अहम वदामि, भवन्तः ध्यानपूर्वकं शृण्वन्तु। प्रबल प्रेम के पाले पर कर, प्रबल प्रेम के पाले पर कर प्रभु को नियम बदलते देखा। प्रबल प्रेम के पाले पर कर प्रभु को नियम बदलते देखा। अपना मान भले टल जाए, भक्त का मान न टलते देखा। सर्वशास्त्र शिरोमणि श्रीमद् भगवद गीतायाम अस्मिन् श्लोके भगवान अपि प्रतिज्ञां करोति स्वभक्तानां कल्याणाय साधूनां परित्राणाय च। अस्मिन् श्लोके भगवतः संकल्पः अस्ति यत् अहं स्वभक्तस्य मनोकामनां तेनैव प्रकारेण पूरयामि येन प्रकारेण सः स्वमनोकामनां प्रकटयति। तर्हि आगच्छतु भवन्तः, पुनः श्लोकं गायामः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। भैया बहन, इमं श्लोकं सस्वरं स्मरन्तु, गायनस्य अभ्यासं कुर्वन्तु। पुनः स्व उत्तर पुस्तिकायाम् अस्य श्लोकस्य सरलार्थं हिंदी भाषायामेव लिखन्तु। ध्यानपूर्वकं शृण्वन्तु भवन्तः। गृहकार्यं ददामि। अस्य श्लोकस्य सस्वर गायनस्य अभ्यासं कुर्वन्तु, गायन्तु। स्व उत्तर पुस्तिकायाम् इमं श्लोकं लिखित्वा सरलार्थमपि लिखन्तु। शुभमस्तु तावत्। जय महावीरी। ओम शांति।